श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं षट्षष्टितमः सर्गः। जांबवान् हनुमन्तं वायोः सकाशात् अञ्जनायां संभवं हनुमन् नाम प्राप्ति कारणं ब्रह्मादिभ्यो वरलाभं च तवेति कथयन् प्रभाव वर्णन पूर्वकं कपिकुल विपदनाय जलधितरणे तं प्रवर्तयति। अनेक शत सहस्रीं विषन्नां हरिवाहिनीं जाम्बवान् समुदीक्षैवं हनुमन्तमथाब्रवीत् वीरवानरलोकस्य सर्वशास्त्रविदाम्बर तूष्णीमेकान्तमाश्रित्य हनुमान् किं न जल्पसि हनुमन् हरिराजस्य सुग्रीवस्य समोह्यसि रामलक्ष्मणयोश्चापि तेजसा च बलेन च अरिष्टनेमिनः पुत्रो वैनतेयो महाबलः गरुत्मानिव विख्यात उत्तमः सर्वपक्षिणां बहुशो हि मया दृष्टः सागरे स महाबलः भुजङ्गानुद्धरन् पक्षी महाबाहुर्महाबलः पक्षयोर्यद्बलं तस्य भुजवीर्यबलं तव विक्रमश्चापि तेजश्च न ते तेनापहीयते बलं बुद्धिश्च तेजश्च सत्त्वं च हरिपुङ्गव विशिष्टं सर्वभूतेषु किमात्मानं न सज्जसे अप्सराप्सरसां श्रेष्ठा विख्याता पुञ्जिकस्थला अञ्जनेति परिख्याता पत्नी केसरिनो हरेः विख्याता त्रिषु लोकेषु रूपेण प्रतिमा भुवि अभिशापादभूत् अभूतात् कपित्वे कामरूपिणी दुविता वानरेन्द्रस्य कुञ्जरस्य महात्मनः कपित्वे चारु सर्वाङ्गी कदाचित् कामरूपिणी मानुषं विग्रहं कृत्वा रूपयौवनशालिनी विचित्रमाल्याभरणा कदाचित् क्षौमधारिणी अचरत् पर्वतस्याग्रे प्रावृडम्बुज अम्बुदसन्निभे तस्या वस्त्रं विशालाक्ष्याः पीतं रक्तदशं शुभम् स्थितायाः पर्वतस्याग्रे मारुतोपहरच्छनैः सददशततस्तस्य वृत्तावूरुसुसंहतौ स्थनौ च पीनौ सहितौ सुजातं चारु नाचाननं ताम्बलादाय यत श्रोणीं तनुमध्यां यशस्विनीं दृष्ट्वैव शुभ सर्वाङ्गीं पवनः काममोहितः सतां भुजाभ्यां दीर्घाभ्यां पर्यश्वजन मारुतः मन्मताविष्ट सर्वाङ्गो गगत्सा तामनिन्दितां सा तु तत्रैव सम्भ्रान्ता सुव्रता वाक्यमब्रवीत् एकपत्नी व्रतमिदं को नाशयितुमिच्छति अञ्जना यावच श्रुत्वा मारुतः प्रत्यभाषत न त्वां हिंसामि शुश्रोणी मा भूते मनसो भयं मनसास्मि गतो यत्त्वां परिष्वज्य यशस्विनी वीर्यवान् बुद्धिसम्पन्नस्तव पुत्रो भविष्यति महासत्त्वो महातेज महाबलपराक्रमः लङ्घने प्लवने चैव भविष्यति मया समः एवमुक्ता ततस्तुष्टा जननी ते महाकपे सुगुहायां त्वां महाबाहो प्रजज्ञे प्लवगर्षभ अभ्युत्थितं ततः सूर्यं वालो दृष्ट्वा महावने फलं चेति जिदृक्षु त्वम् उत्पत्याभ्युत्पतो दिवं शतानि त्रीणि गन्ताय गत्वात योजनानां महाकपे तेजसा तस्य निर्धूतो न विषादं गतस्ततः
त्वामप्युगत अप्युपगतं तूर्णमन्तरिक्षं महाकपे क्षिप्तमिन्द्रेण ते वज्रं कोपाविष्टेन तेजसा तदा शैलाग्रिशिखरे वामोहनुरभज्यत ततो विनामधेयं ते हनुमानिति कीर्तितं ततस्त्वां निहतं दृष्ट्वा वायुर्गत् वायुर्गन्धवः स्वयं त्रैलोक्यं वृषसंक्रुद्धो नववौ वै प्रभञ्जनः सम्भ्रान्ताश्चसुरा सर्वे त्रैलोक्ये क्षुभिते सति प्रसादयन्ति संक्रुद्धं मारुतं भुवनेश्वराः प्रसादिते च पवने ब्रह्मास्तुभ्यं वरं ददौ अशस्त्रवध्यतां तात समरे सत्यविक्रम वज्रश्च च निपातेन विरुजं त्वां समीक्ष्य च सहस्रे नेत्रपीतात्मा ददौ ते वरमुत्तमं स्वच्छन्दतश्च मरणं तव स्यादिति वै प्रभो स्वत्वं केसरिनः पुत्रः क्षेत्रजो भीमविक्रमः मारुतस्यौरसः पुत्रस्तेजसा चापि तत्समः त्वं हि वायुसुतो वत्स प्लवने चापि तत्समः वयमद्यगतप्राणा भवानस्मासु साम्प्रतं दाक्ष्यविक्रम सम्पन्नः कपिराज इवापरः त्रिविक्रमे मया तात सशैलवनकानना त्रिसप्त कृत्वः पृथिवी परिक्रान्ता प्रदक्षिणं तदा चौषधयोस्माभिः सञ्चिता देवशासनात् निर्मत्य ममृतं याभिस्तदानीं नो महद्बलम् इदानीमहं वृद्धः परिहीनपराक्रमः साम्प्रतं कालमस्माकं भवान् सर्वगुणान्वितः तद्विजृम्भक विक्रान्त प्लवतामुत्तमो ह्यसि त्वद्वीर्यं द्रष्टुकामाहि सर्वा वानरवाहिनी उत्तिष्ठ हरिशार्दूल लङ्घयस्व महार्णवं पराहि सर्वभूतानां हनुमन्या गतिस्तव विषण्णा हरयः सर्वे हनुमान् किमुपेक्षते पेक्षसे विक्रमस्व महावेग विष्णुस्त्रीन् विक्रमानिव ततः कपीनां ऋषभेण चोदितः प्रतीतवेगः पवनात्मजः कपिः प्रहर्षयस्तां हरिवीरवाहिनी चकाररूपं पवनात्मजस्तथा इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे षट्षष्टितमः सर्गः।